ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि ब्राह्मण माने गोटे खाइले शांति हेबे त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवधातारम् अवानुचानम् अवशिष्यमरूपम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवऊर्ध्वातात् अवोधरातात् सर्वतोमान् पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्ददिव्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वं जायते सर्वं जगदिदं तत्त्वं तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवः स्वरं गणादीं पूर्वमोचाद्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्त्यरूपं बिन्दुरतररूपं नादः सन्धानं संगहितसन्धिः सैषा गणेशविद्या गणकऋषिः निद्रुतगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं जवरदं हस्ते विभ्राणमुषध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमर्चितम् आत्रिभूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परं देवं ध्यायति नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमो प्रमदपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः ओम एतदार्थवशिषंसोऽधीयते य ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्नमध्यते स सर्वतः सुखमवेदते स पञ्चमहापापात् प्रमुच्यते सायं मधियानो दिवसकृतं पापं नाशयति प्रातर्ध्यानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जाज्ञानः पापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशिष्यम् अशिष्याय न देयं यो यदि मोहादास्यति स पापी भवति सहस्रावर्तनाद्यं य काममधीयते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चन्ति स वाग्मी भवति चतुर्थ्याम् अनसंजपति स विद्यावान् भवति इति अथर्ववाक्यम् ब्रह्माद्याचरणं विद्या न विवेति कदाचनिति यो ध्रुवाङ्करे यजति स वैश्रवणोपमो भवति यो लाजयति स यशवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति सः वञ्चितफलमाप्नोति स साज्यसमिधैर्यजति स सर्वं लभते अष्टो ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चसि भवति सूर्यग्रहे महानद्यां प्रतिमाससन्निधौ वा जप्ता सिद्धिमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इति उपनिषद ओम शान्तिः शान्तिः शान्तिः।